ईश्वरस्य कीदृश किमेषः ईश्वरवादी उत निरीश्वरवादी इति विषये काचन चर्चा अत्र प्रस्तूयते। पूर्णप्रज्ञ संशोधन मंदिरस्य निदेशकेभ्यः पूज्येभ्यः गुरुभ्यः श्री आनंदतीर्थ नागसंपिगे महोदयेभ्यः नमांसि भूयांसि। एवं अत्र सन्निहितेभ्यः विद्वद्भ्यः नमांसि। योगः चित्तवृत्ति निरोधः इति पतंजलेः मतम्। यद्यपि नायं पतंजलिः स्वयं प्रथमं योगशास्त्रं विरचयामास। भगवता देवहूतिसूनना कपिलेन आरब्धः योगः यः भागवतादिषु पुराणादिषु अस्मासु दृश्यते स एव योगः ततः चतुर्मुख ब्रह्मणा प्रवृत्तः। स एव योगः पुराणेषु महाभारतस्य भीष्मपर्वणि दृश्यमानायां भगवद्गीतायां च तत्र तत्र उपलभ्यते। श्रीकृष्णः गीतायां 6 अध्याये स्थिरमासनमात्मनः इत्यादिना आसन प्राणायामादि स्वागत भाषणं कर्तुं शक्यते वा? हेलो विचारं प्रस्तावयामः। स्वागत भाषणं कर्तुं शक्यते वा? अवश्यं अवश्यं। हाँ, रामाय रामभद्राय रामचंद्राय वेसे रघुनाथाय नाथाय सीताया पतये नमः। नमस्सभाय मान्याः। तत्र भवन्तः जानन्त्येव यत् पातंजल योगदर्शनमधिकृत्य विशिष्ट व्याख्यानमाला इयं केन्द्रीय संस्कृत विश्वविद्यालयस्य सूचनानुसारेण पूर्णप्रज्ञ संशोधन मंदिरद्वारा आयोजिता अस्ति। अस्यां व्याख्यानमालायाम् अस्मिन् दिने योगनये ईश्वरस्वरूपम् इति विषयमधिकृत्य प्रबन्धं प्रस्तोतुम् अस्माकं पुरतः उपस्थिताः सन्ति पूर्णप्रज्ञ संस्कृत कलाशालायाः प्रांशुपालाः डॉक्टर एच सत्यनारायणराव महाभागाः। ये च पूर्णप्रज्ञ विद्यापीठे 10 वर्षाणि अधीत्य पश्चात् वर्षद्वयपर्यन्तं श्री श्री विश्वेशतीर्थ श्रीमत् चरणानां सविधे श्रीमन्न्यायसुधाध्ययन ग्रन्थम् अकुर्वन्। एतदभ्यन्तरे एव ते चामराजेन्द्र संस्कृत कलाशालातः न्यायविद्वान् इति पदवीं च प्राप्नुवन्। न केवलम् एतावत् अपि च पूर्णप्रज्ञ संशोधन मंदिरतः विद्यावारिधि पदवीम् अपि ते लेभिरे। इदानीं पूर्णप्रज्ञ स्नातकोत्तर संस्कृत कलाशालायाः प्रांशुपालो भूत्वा न्यायशास्त्रादि नैकशास्त्राणि छात्रान् बोधयन्तः सन्ति। नैके प्रशस्तिभाजाम् एतेषां मार्गदर्शने नैके छात्राः PhD कुर्वन्तः सन्ति। संस्कृत भाषायां कर्नाटक भाषायां च एतैः बहुग्रन्थाः रचिताः सन्ति। नैक गोष्ठीषु विद्वत्पूर्ण प्रबन्ध प्रस्तुत्य नैक पत्रिकासु दत्तलेखनैश्च प्रथिता एते इदानीमपि अन्तर्जाल माध्यमेन शिष्यान् प्रति पाठं कुर्वन्तः विलसन्ति। एतेषां कृते संशोधन मंदिर पक्षतः केन्द्रीय संस्कृत विश्वविद्यालय पक्षतश्च हृत्पूर्वकं स्वागतम् इति व्याहरामि। अपि च अस्याम् उपन्यासमालायां धृतभागेभ्यः विद्वत्तल्लजेभ्यः सर्वेभ्यः छात्रेभ्यः जिज्ञासुभ्यश्च हृत्पूर्वकं स्वागतं व्याहरामि। इदानीं डॉक्टर एच सत्यनारायणराव महाभागः स्वीय विशिष्ट व्याख्यानेन सर्वान् तोषयन्तु इति। नमस्काराः। प्रारभे योगनये ईश्वरस्वरूपम् इति विषयमधिकृत्य किञ्चित् प्रस्तुतम्।
ಸಾಂಖ್ಯಯೋಗವು ಭಾರತೀಯ ದರ್ಶನೇಶು ವಿಶಿಷ್ಟಂ ಸ್ಥಾನಂ ಅಲಂಕುರುತಃ. ಕಪಿಲೇನ ಪ್ರವೃತ್ತಂ ಸಾಂಖ್ಯಂ ನಿರೀಶ್ವರ ಸಾಂಖ್ಯಂ ಇತಿ ಲೋಕೆ ಪ್ರಥಿತಂ. ಯತ್ರ ಸಾಂಖ್ಯೆ ಈಶ್ವರಃ ಪ್ರತಿಪಾದ್ಯತೆ ಈಶ್ವರ ಸ್ವರೂಪಂ ಕಥ್ಯತೆ ತತ್ಸಾಂಖ್ಯಂ ಯೋಗ ಶಬ್ದಾಭಿಧೇಯಂ ಇತಿ ಸರ್ವತ್ರ ವ್ಯವಹಾರ. ಸಾಂಖ್ಯಂ ಪೂರ್ವೋ ಭಾಗಃ ಯೋಗಃ ಉತ್ತರೋ ಭಾಗಃ. ಯಥಾ ಮೀಮಾಂಸಾ ಶಾಸ್ತ್ರೆ ಷೋಡಶಲಕ್ಷಣ್ಯಾಂ ದ್ವಾದಶಲಕ್ಷಣೀ ಪೂರ್ವಮೀಮಾಂಸಾ ಇತ್ಯಭಿಧೀಯತೆ. ತತಶ್ಚ ಚತ್ವಾರಃ ಅಧ್ಯಾಯಾಃ ಅಥಾತೋ ಬ್ರಹ್ಮಜಿಜ್ಞಾಸಾ ಇತ್ಯಾರಭ್ಯ ಬ್ರಹ್ಮಕಾಂಡಃ ಉತ್ತರಮೀಮಾಂಸಾ ಇತ್ಯಭಿಧೀಯತೆ. ತದ್ವತ್ ತತ್ರ ಯಥಾ ಮೀಮಾಂಸಾಶಾಸ್ತ್ರಸ್ಯ ಐಕ್ಯೇಪಿ ಕರ್ಮ ಬ್ರಹ್ಮ ರೂಪ ಪ್ರತಿಪಾದ್ಯ ಭೇದಾತ್ ಪೂರ್ವಮೀಮಾಂಸಾ ಉತ್ತರಮೀಮಾಂಸಾ ಇತಿ ಶಾಸ್ತ್ರ ಭೇದಃ ತದ್ವತ್ ಸಾಂಖ್ಯ ಯೋಗಯೋಃ ಐಕ್ಯೇಪಿ ಈಶ್ವರಂ ಅಂಗೀಕೃತ್ಯ ಪ್ರವೃತ್ತಂ ಈಶ್ವರಂ ಅನಂಗೀಕೃತ್ಯ ಪ್ರವೃತ್ತಂ ಇತ್ಯೇವಂ ನಿರೀಶ್ವರತ್ವ ಸೇಶ್ವರತ್ವ ಭೇದಾತ್ ಸಾಂಖ್ಯಯೋಗಯೋಃ ನಯಭೇದಃ ಶಾಸ್ತ್ರ ಭಿನ್ನತಾ ಇತ್ಯೇವಂ ಜಾನಂತಿ ಸರ್ವೇ ವಿದುಷಃ. ಸಾಂಖ್ಯೇ ಅಪಿ ಸೇಶ್ವರ ಸಾಂಖ್ಯ ನಿರೀಶ್ವರ ಸಾಂಖ್ಯ ಇತಿ ಭೇದಃ ಅಸ್ತಿ. ನೇದಂ ಶೇಂಖರ ಸೇಶ್ವರ ಸಾಂಖ್ಯಂ ಇತ್ಯಭಿಧೇಯಂ ಯೋಗಶಾಸ್ತ್ರಂ ಇತ್ಯಪಿ ಕೇಚನ ವದಂತಿ. ತತ್ರ ಇದಾನೀಂ ಚಿಂತಾ ಮಾಸ್ತು. ಯದ್ಯಪಿ ಯತ್ ಸಾಂಖ್ಯಂ ಈಶ್ವರ ಕೃಷ್ಣಾದಿಭಿಃ ವಿರಚಿತೇಷು ಸಾಂಖ್ಯಕಾರಿಕಾದಿಷು ದೃಶ್ಯತೆ ತದಿದಂ ಸಾಂಖ್ಯಂ ನಿರೀಶ್ವರಮೇವ ದೃಶ್ಯತೆ. ತತ್ರ ಸರ್ವಜ್ಞಃ ಸರ್ವಶಕ್ತಃ ಜಗತ್ಸ್ರಷ್ಟಾ ಈಶ್ವರಾಭಿಧೇಯಃ ಪರಮಾತ್ಮ ನೈವ ಅಭ್ಯುಪಗತಃ. ಪರಂತು ಇತಿಹಾಸ ಪುರಾಣಾದಿಷು ದೇವಹೂತಿಸುತೇನ ಕಪಿಲೇನ ಭಗವತಾ ಕರ್ದಮಸುತೇನ ಕಪಿಲೇನ ಭಗವತಾ ಸ್ವಮಾತ್ರೇ ದೇವಹೂತ್ಯೈ ಯದುಪದಿಷ್ಟಂ ಸಾಂಖ್ಯಂ ತಚ್ಚ ಸೇಶ್ವರಮೇವ ಉಪಲಭ್ಯತೆ. ಸಾಂಖ್ಯಸ್ಯ ಯೋಗಸ್ಯ ಚ ಭೇದೋ ನ ದೃಶ್ಯತೆ. ಶುದ್ಧಾತ್ಮ ತತ್ವವಿಜ್ಞಾನಂ ಸಾಂಖ್ಯಮಿತ್ಯಭಿಧೀಯತೆ. ಸಾಂಖ್ಯಂ ಇತಿ ಶಬ್ದಸ್ಯ ಅರ್ಥಃ ಶುದ್ಧಾತ್ಮ ತತ್ವವಿಜ್ಞಾನಂ. ಖ್ಯಾ ಇತಿ ಶಬ್ದಃ ಖ್ಯಾ ಪ್ರಕಥನೆ ಇತಿ ಧಾತುನಾ ನಿಷ್ಪನ್ನಃ. ಖ್ಯಾತಿಃ ಜ್ಞಾನಂ. ಸಂಖ್ಯಾತಿಃ ಅಥವಾ ಸಂಖ್ಯಾ ಇತಿ ಶಬ್ದಸ್ಯ ಯಥಾರ್ಥ ಜ್ಞಾನಂ ಇತ್ಯರ್ಥಃ. ಪರಮಾತ್ಮ ತತ್ವಜ್ಞಾನಂ ಸಂಖ್ಯಾ. ಸಂಖ್ಯಾಂ ಅಧಿಕೃತ್ಯ ಪ್ರವೃತ್ತಂ ಶಾಸ್ತ್ರಂ ಸಾಂಖ್ಯಂ ತದೇವ ಶುದ್ಧಾತ್ಮ ತತ್ವವಿಜ್ಞಾನಂ ಇತಿ ವ್ಯವಹ್ರಿಯತೆ. ಯಾವತ್ಪರ್ಯಂತಂ ಆತ್ಮನಃ ಜ್ಞಾನಂ ನಾಸ್ತಿ ತಾವತ್ಪರ್ಯಂತಂ ಚಿತ್ತವೃತ್ತಿ ನಿರೋಧ ಸ್ವರೂಪೋ ಯೋಗಃ ನಾನುಷ್ಠೇಯೋ ಭವತಿ. ಚಿತ್ತವೃತ್ತಿ ನಿರೋಧಃ ಇತ್ಯಸ್ಯ ಕೋರ್ಥಃ ಚಿತ್ತವೃತ್ತಿಃ ಚಿತ್ತಸ್ಯ ಮನಸಃ ಪ್ರವೃತ್ತಯಃ ರಾಗ ದ್ವೇಷಾದಯಃ ಜ್ಞಾನ ಸಂಶಯಾದಯಃ ಏತೇ ಸರ್ವೇ ಚಿತ್ತವೃತ್ತಿ ಸ್ವರೂಪಭೂತಾಃ ಕಥಂ ನಿರುಧ್ಯಂತೆ ಇತಿ ಪ್ರಶ್ನಃ. ತಾದೃಶ ಚಿತ್ತವೃತ್ತೀನಾಂ ರಾಗದ್ವೇಷಾದೀನಾಂ ನಿರೋಧಃ ತದಾ ಏವ ಕರ್ತುಂ ಶಕ್ಯತೆ ಯದಾ ಯಮ ನಿಯಮ ಆಸನ ಪ್ರಾಣಾಯಾಮಾದಿಷು ವಯಂ ಬದ್ಧಮೂಲಾ ಭವೇಮ. ಆಸನ ಪ್ರಾಣಾಯಾಮಾದಿನ ಚಿತ್ತವೃತ್ತೀನಾಂ ನಿರೋಧ ಕರ್ತುಂ ಶಕ್ಯತೆ. ಅತಯೇವ ಯಮನಿಯಮ ಆಸನ ಪ್ರಾಣಾಯಾಮ ಪ್ರತ್ಯಾಹಾರ ರೂಪಸ್ಯ ಪಂಚಕಸ್ಯ ಯೋಗಾಂಗತ್ವಂ ಉಕ್ತಮಸ್ತಿ. ಯೋಗಸ್ಯ ಚಿತ್ತವೃತ್ತಿ ನಿರೋಧಸ್ಯ ಅಂಗಭೂತ
यमः इत्युक्ते तत्र अपेक्षितानां गुणानां स्वीकारः कर्तव्यः। अहिंसा सत्यास्तेय इत्यादि यमाः ये प्रतिपाद्यन्ते तत्र तु हिंसादीनां त्यागः अपि अपेक्ष्यते। अनपेक्षितानां गुणानां त्याग एव अयं नियमः इत्युच्यते। तेषु नियमेषु ईश्वरार्चनमपि भगवदर्चनमप्येकम्। भगवदर्चनेन चित्तवृत्तिनिरोधः कर्तुं शक्यते। मनुष्यः मानवः अल्पशक्तिः, तस्य मनसा भगवतः सन्निधानं किञ्चित् विशिष्टस्य सन्निधानं प्रति मनसः गमनं भवेत्। विशिष्टं प्रति मनोगमनं योग साधनम् इति एतदुच्यते। विशिष्टं प्रति मनसः गमनं तदा एव भवति तस्मिन् विशिष्टे आसक्तिः भवेत्, प्रीतिः भवेत्, भक्तिः भवेत्। प्रीतिरेव भक्तिः। यत्र प्रीतौ माहात्म्य ज्ञानम् अपि अंतर्गतं भवति तदा सा एव प्रीतिः भक्तिरित्युच्यते। मात्रा क्रियते प्रीतिः पुत्रादिषु, परन्तु तत्र माहात्म्य ज्ञानं नास्ति, अत एव सा प्रीतिः वात्सल्यम् इत्यभिधीयते न तु भक्तिरिति। पत्या क्रियते प्रीतिः कान्तायाम्, अस्यामपि प्रीतौ नास्ति माहात्म्य ज्ञानमिति, एषा प्रीतिः प्रेम इत्यभिधीयते न तु भक्तिरिति। भक्तिः इति सा प्रीतिः अभिधीयते यस्यां प्रीतौ माहात्म्य ज्ञानं स्यात्, यथा शिष्यस्य गुरौ, यथा वा भक्तस्य देवे। तत्र अथवा पुत्रस्य पितरि पितृभक्तिः इति व्यवह्रियते। तत्र माहात्म्य ज्ञानपूर्वक सुदृढ़ स्नेह एव भक्तिरित्यभिधीयते। माहात्म्य ज्ञानं तु विशिष्टे वस्तिनि अपेक्षितं भवति। तच्च माहात्म्यं यदि न्यूनं स्यात् तर्हि सा भक्तिरपि न्यूना भवति इति योगस्य भवति प्रतिबन्धः। एतदर्थम् ईश्वरः यदि स्वीक्रियते, यत्र विशिष्टे वस्तुनि मनसः वृत्तिः, मनसः गमनं भवति, तादृशं विशिष्टं वस्तु यदि परमात्मा स्वीक्रियते तदा तत्र विशिष्य भक्तिः भवितुमर्हति। मनसः अन्यासु सर्वासु वृत्तिषु प्रवृत्तस्य मनसः समग्रतया आकर्षणं कृत्वा एकस्मिन् तत्त्वे तस्य मनसः प्रणिधानं कर्तुं शक्यते इत्यतः भगवति मनसः योगः सुकरः फलप्रदश्च इत्यभिप्रायेण योगसूत्रकृता पतञ्जलिना ईश्वर प्रणिधानं सूत्रितम् ईश्वर प्रणिधानाद्वा इति। इत्थञ्च योगशास्त्रे ईश्वरस्य स्थानमस्ति इति स्पष्टं विजानीमो वयम्। परन्तु इदं ज्ञातव्यम्, ईश्वरः योगे नियमेन नापेक्ष्यते। योगशास्त्रे पतञ्जलेः नास्त्ययम् अभिप्रायः योगे परमात्मा अवश्यम् अपेक्ष्यते इति। ईश्वर प्रणिधानाद् वा इति वाकारेण सूचयति। तत् सः ईश्वर प्रणिधानेन योगं कर्तुं शक्नुमः, अथवा किमपि विशिष्टम् अन्यद्वस्तु स्वीकृत्य तत्रापि वयं मनसः चित्तवृत्तीनां निरोधं कर्तुं शक्नुमः। चित्तवृत्तिनिरोधकाले चित्तस्य समग्रतया एकाग्रता ईश्वरे एव भवेत् इति नास्ति नियमः इत्यभिभवेति महर्षिः पतञ्जलिः। इदमत्र अस्माभिः अवधातव्यम्। योगशास्त्रस्य मूलप्रवर्तकः नास्ति पतञ्जलिः। अयञ्च पूर्वेषां सूरीणां, पूर्वेषां विदुषां योगतत्त्वज्ञानिनां यानि वचनानि तानि सर्वाणि अपि अल्पीयसा वाक्यप्रबन्धेन संजग्राः यानि योगसूत्राणि अस्माभिः पठ्यन्ते। प्रप्रथमं योगशास्त्रस्य प्रणेता योऽयं सांख्यप्रणेता कपिलः स एव। भगवान् श्रीमन्नारायणः यः कपिलत्वेन अवाततार स एव कपिलः योगस्य विषयेपि बहु उवाच। तस्य संग्रहः भागवतादिषु पुराणेषु दृश्यते।
योगस्य लक्षणं वक्ष्ये सबीजस्य नृपात्मजे इत्याद्यारभ्य सबीजस्य योगस्य लक्षणं वक्ष्ये सबीजो योगः निर्बीजो योगः इति द्विविधः इति पतंजलिरपि अभ्युपगच्छति। सबीजो योगः इत्युक्ते यत्र प्रणवादिरूप बीज सहितो योगो भवति, यत्र सर्व प्रपंचस्य बीजम् अव्ययम् इति विष्णु सहस्रनामादिषु प्रतिपाद्यं बीजं लोक कारणं ईश्वर तत्वं योगे विषयत्वेन स्वीक्रियते, सोऽयं योगः सबीजो योगः। यत्र तु ईश्वरः न विषयीक्रियते, केवलं सूचिकायाः अग्रं वा दीपस्य ज्वाला वा किमपि किंचित् वस्तु स्वीकृत्य यदि मनसः चित्तस्य वृत्तीनां निरोधः क्रियते सोऽयं योगः। यद्यपि लौकिकं किंचित् फलं प्रददाति अथापि मोक्षादिफले पारत्रिके अस्य उपयोगो नास्ति, तादृशो योगः निर्बीजो योगः। ऐहिक सामर्थ्य वृद्ध्यर्थं निर्बीजो योगः भवति, पारत्रिक सामर्थ्य वृद्ध्यर्थं पारत्रिक निश्रेयसाय भवति सबीजो योगः। तदुभयं मनसि कृत्य पतंजलिः ईश्वर प्रणिधानाद्वा इत्याह। तत्र वाकारः अनास्थायाम् इति नार्थः। तस्मिन् तस्य आस्था नास्ति, ईश्वरस्य प्रणिधाने ईश्वरे भक्तिकरणे तस्य आस्था नास्ति इति नाभिप्रायः। योगः द्विविधः वर्तते, लौकिक फलप्राप्तये योगः, पारत्रिक फलप्राप्तये च योगः। यत्र लौकिक फलप्राप्तये योगः तत्र नापेक्षितो ईश्वरः, केवलं मनसः एकाग्रीकरणं, तदर्थं यमनियम आसन प्राणायाम प्रत्याहारादीनाम् उपयोगः। किंचित् वस्तु प्रणिधाय ईश्वरस्तु तत्र नापेक्ष्यते इति स्थितिः। ईश्वरस्तु अपेक्ष्यते पारत्रिक फलप्राप्तये। एतदर्थमेव महर्षि कपिलः 25 योगान् प्रप्रथमं विधाय यमनियम आसन प्राणायामादीनाम् एव आन्तरं विभागं स्वीकृत्य सधर्माचरणं शक्त्या विधर्माच्च निवर्तनं दैवलब्धेन संतोषः संतृप्तिः इति यावत् इत्यादीनां सर्वेषां योग तत्त्वानां निरूपणं करोति। ततश्च ईश्वरे चित्तस्य धारणा इति वदति। जितासनः जितश्वासः जितसंगो जितेन्द्रियः स्थूले भगवतो रूपे मनः संधारयेत् धिया। एषा एव संधारणा। धारणा ध्यानं समाधिः इति योगांगेषु अन्तिमं त्रयं वर्तते। तत्र धारणा शब्दस्य अर्थः खण्डस्मृतिः धारणा स्यात् अखण्डा ध्यानमुच्यते। खण्डस्मृतिः भगवतः चिन्तनम् अल्पीयसि काले भवति, अनन्तरं च गच्छति, एषा स्मृतिः धारणा इत्युच्यते। अथवा खण्डस्मृतिः इत्युक्ते भगवतः समग्रस्य रूपस्य एकदा एव एकक्षणे एव स्मरणं नास्ति, केवलं भगवतः मुखस्य अनुसंधानम् अथवा भगवतः हस्ते विद्यमानस्य शंखचक्रादिरूपस्य आयुधस्य अथवा त्रिशूलादिरूपस्य आयुधस्य खण्डशः स्मरणम्। अखण्डस्य भगवतः स्मरणं नास्ति, चक्षुषः केवलं स्मरणं। केवलं भगवतः पादारविन्दस्य संचिन्तयेत् भगवतश्चरणारविन्दं वज्राङ्कुशध्वज सरोरुह लाञ्छनाढ्यम् इत्याद्युक्तक्रमेण केवलं भगवतः एकस्य अवयवस्य स्मरणम्। एतत्तु खण्डस्मृतिरित्युच्यते। एतदेव धारणा इति शब्देन कथ्यते। यत्र च अखण्डा स्मृतिः भवति, समग्रस्य भगवतः पादादि केशपर्यन्तं रूपम् अस्माकं चित्ते संस्थाप्यते, अखण्डा स्मृतिः, सा ध्यानमुच्यते। अखण्डा स्मृतिः इत्यत्र अन्योप्यर्थः अस्ति। मध्ये विच्छेदो न भवति। पद्मासनेन उपविश्य यदा मनसः एकाग्रीकरणं भवति, भगवतः स्थूलरूपं मनसि तिष्ठति, तच्च रूपम् एकहोरापर्यन्तं समग्रतया तिष्ठति,
मध्ये विच्छेदो न भवति अखंड स्मृतिरेषा अस्ति खंडनं मध्ये नास्ति एषा एव स्मृतिः ध्यानम् इत्युच्यते अप्रयत्नात् समाधिः भवति अत्र धारण ध्यानादिषु प्रयत्नः अत्यन्तम् अपेक्ष्यते अन्यथा तु मनः बहिर्गच्छेत् तत्र विशिष्य प्रयत्नः अपेक्षितः परन्तु प्रयत्नं विनापि यदि मनः समाहितं भवति भगवति तादृशी स्थितिरेव समाधिः यत्र समाहितं मनः समाधिः प्रयत्नं विना समाधाने तत्र समाधि शब्दाभिधेयता इत्येवं स्थितिः कपिलेन प्रतिपादिता योगश्चित्तवृत्ति निरोधः इत्यारभ्य तस्यैव संग्रहः क्रियमाणः वर्तते पतञ्जलिना योऽयं कपिलेन योगः सबीज योगः प्रत्यपादि तस्यैव विस्तारः उपनिषदादिषु अपि दृश्यते उपनिषदि विद्यमान एव विषयः यद्यपि कपिलेन प्रतिपादितः श्वेताश्वतरोपनिषदि योगस्य विचारः अस्माभिः दृश्यते आथर्वणोपनिषदि शतञ्चैका हृदयस्य नाड्यः तासु मूर्धानम् अभिनिसृतैका तयोर्ध्वमायन्नमृतत्वमेति इत्यादिषु सप्तचक्रे षडर आहुरर्पितम् इत्यादि मंत्रेषु योग विषयः उपनिषत्सु अपि प्रतिपाद्यः दृश्यते उपनिषत्सु भागवतादि पुराणेषु ततश्च विष्णुपुराणस्य क्वचित् विष्णु अंशभागे अन्येषु ब्रह्माण्डादि पुराणेषु स्कान्दपुराणे योग विषयः विशिष्य निरूपी तेतेषां सर्वेषां योग विषयाणां संग्रहः अत्र पतञ्जलिना क्रियते अत एव सः प्रथमं सूत्रं सूत्रयामास अथ योगानुशासनम् अथ योगशासनम् इति नोवाच शासनं न इदम् अनुशासनम् अनुसृत्य शास्ति पूर्वेषां सूरीणां वचांसि सर्वाणि अनुसृत्य मया तस्य संग्रह रूपेण इदं सूत्रं सूत्र चतुष्टय पाद चतुष्टयात्मकम् इदं सूत्रं योगसूत्रं मया अभिधीयते इति खलु अथ योगानुशासनम् इत्यस्य अर्थः तथा च योगानाम् अनुसृत्य शासनमिदम् योगश्चित्तवृत्ति निरोधः इति एतस्य सर्वस्यापि संगृहीतः अर्थः योगे शरीर निरोधः भवति यद्यपि यमनियमादिषु आसनेषु अपि शरीरस्य निरोधः अस्ति वाक्यानां करणानां निरोधः अस्ति सर्वेषां निरोधः इन्द्रियजयः अत्र उच्यते अथापि इदं सर्वं किमर्थम् अपेक्ष्यते चित्तवृत्ति निरोधाय अपेक्ष्यते इत्थञ्च योगः अन्तः अस्मान् स्थापयति यागः यथा वाक्यकरणेषु अस्मान् प्रतिष्ठापयति सुक्सुर सम्मार्जन आज्यहोमादि विषयेषु योगः तावत् अस्मान् अंतर्विषयेषु अंतःकरणे संस्थापयति इति विशेषः एवं अंतःप्रवेशाय यागो भवति अत एव योगो भवति योगः अयम् अंतर्योगः वाक्ययोगं समाप्यैवम् अंतर्यागं समारभेत् इत्याह स्कान्दपुराणे भगवान् व्यासः वाक्ययोगः अथवा वाक्ययागः इत्युक्ते देवतार्चनादिरूपः वैश्वदेव औपासनकरणादि स्वरूपः श्रौतस्मार्त यागादिरूपः सोमयाग पशुयागादिरूपः अयं वाक्ययागः अथवा वाक्ययोगः ततस्तु अंतर्यागः अथवा अंतर्योगः इत्युक्ते ध्यानादिरूपः अत्र ध्याने ईश्वरस्य स्थानम् अस्ति न वा इति विमर्शे अस्माभिः इदं सूत्रम् इदानीम् उल्लिखितम् ईश्वर प्रणिधानाद्वा इति इत्थञ्च भगवान् पतञ्जलिः ईश्वरस्य प्रणिधानं कर्तव्यम् इत्यभ्युपगच्छति प्रणिधानं नाम भक्तियोगः इति तस्यैव अर्थः प्रकर्षेण निधानं भगवति ईश्वरे मनसः प्रकर्षेण निधानं प्रणिधानम् इति कथ्यते अत्र ईश्वर शब्दं प्रायुङ्क्त सूत्रकारः ईश्वरो नाम सर्वनियामकः ईष्टे इति ईशः ईश एव ईश्वरः इति स्वार्थे वरच् प्रत्यये निष्पन्नोऽयं शब्दः अथवा ईशते इति ईशाः ईशेषु वरः ईश्वरः इत्यपि नैरुक्तं निर्वचनम् अस्माभिः वक्तुं शक्यते ईश्वरः नाम ईशेषु सर्वेषु वरः अनेके सन्ति खलु ईशानाः सर्वे नियमयन्ति
तेषां सर्वेषां नियामकानाम् अपि नियामको यो भवति, ये वरदेशाः भवन्ति तेषामपि यः वरप्रदो भवति तादृशः ईश्वरशब्दाभिधेयो भवति। सर्वनियामकः, न केवलं केषाञ्चन नियामकः, सर्वस्यापि नियामको ईश्वरशब्दाभिधेयो भवति। इत्थञ्च ईश्वर इति शब्दप्रयोगेणैव पतञ्जलिः परमात्मानम् अभ्युपैति इति सिद्धम्। यद्यपि चार्वाकाः ईश्वर शब्दं प्रयुञ्जते, परन्तु तत्र ईश्वर शब्देन ते राजानं वदन्ति। प्रत्यक्षं दृश्यमानो राजा एव ईश्वरः, नान्यः कश्चन ईश्वरोऽस्ति इति चार्वाकाः। तत्र ईश्वर शब्दः योऽयम् अन्येषु आस्तिकेषु दर्शनेषु प्रयुज्यमानो दृश्यते, तस्य ईश्वर शब्दस्य अयमेव राजा अर्थः इति तस्य अभिप्रायः, न तु राजा एव ईश्वरः इति न। योऽयम् ईश्वरत्वेन एते अभ्युपगच्छन्ति सः राजव्यतिरिक्तो नास्ति इति तस्य अभिप्रायः। परन्तु ईश्वर शब्दः राज्ञी अपि वस्तुतः न प्रवर्तते, यतः ईशेषु वरः एव ईश्वरो भवितुमर्हति। राजापि स्वात्मानं न नियन्त्रणं करोति, स्वस्य नियन्त्रणं तस्मिन्नपि नास्ति। मनसः नियन्त्रणं कस्य अस्ति? सर्वेषां मनसां नियन्ता मनसो मनोयत् इत्येवम् उपनिषत् प्रतिपाद्यं ब्रह्म तदेव ईश्वर शब्दाभिधेयं भवितुमर्हति। यथा वैशेषिकाः यथा वा नैयायिकाः ईश्वर शब्देन सर्वनियामकं किञ्चित् परब्रह्म वस्तु एव अभ्युपगच्छन्ति, तदेव ईश्वर शब्देन अत्र पतञ्जलिना अभ्युपगम्यते इति उत्तरेषां सूत्राणां विचारेण वयं ज्ञातुं शक्नुमः। तादृशे सर्वनियामके स च सर्वनियामकः एतादृश एव भवेत् इति नास्ति तत्र आग्रहः। स च यं शैवा समुपासते शिव इति इत्यादि श्लोकोक्तक्रमेण तेषां उपासनायां यादृशे ब्रह्मणि, यादृशे स्वरूपे, यादृशे लिंगे मनः दृढं तिष्ठति, तादृशं प्रियं किंचित् रूपम् ईश्वर स्वरूपं, तस्मिन् ईश्वरे मनः प्रणिधानं कर्तव्यम् इति अस्य सूत्रस्य अभिप्रायः। कोऽयम् ईश्वरः इति ईश्वर स्वरूपम् पुनः पृच्छ्यते चेत् तत्र योगसूत्रकारः वदति सः ईश्वरः क्लेश कर्म विपाकाशयैः अपरामृष्टः पुरुष विशेषः ईश्वरः। इदञ्च प्रथम पादस्य अस्य योगसूत्रस्य पादचतुष्टयं यद्वर्तते तत्र प्रथमः समाधिपादः भवति। तत्र समाधिपादे त्रयोविंशं सूत्रं भवति अयम् ईश्वरः पुरुषविशेषः, पुरुषविशेष ईश्वरः इति। इत्थञ्च सांख्यशास्त्रे योऽयं पुरुषत्वेन उक्तः न केवलम् एकः पुरुषः तेन अभ्युपगतः। सांख्यशास्त्रे मूलप्रकृतिः, अविकृतिः, महदाद्याः प्रकृतिविकृतयः सप्त, षोडशकस्तु विकारः, न प्रकृतिः न विकृतिः पुरुषः इति प्रकृति विकृति विलक्षणभूतः कश्चन पुरुषः तेन पूर्वम् अभ्युपगतः। स च पुरुषः जीवपदाभिधेयः, स च पुरुषः केवलं प्रकृतेः अनुग्राहकः, स्वयं पुष्करपलाशवन् निर्लेपः, सृष्ट्यादिषु सर्वत्रापि प्रकृतिरेव प्रवर्तते, न तु सः पुरुषः। अतः अयं न परमात्मा न ईश्वरः न कुत्रापि ईष्टे, अतः सः ईश्वरो भवितुं नार्हति। अत एव सांख्याः निरीश्वराः कथ्यन्ते। परन्तु अत्र एषः यम् ईश्वरं वदति अयं पुरुषविशेषः इति वदति। तत्र विशेषशब्देन किम् अभिप्रैति? न सांख्यपुरुषवत् अयं पुष्करपलाशवन्निर्लेपः, न सांख्यपुरुषवत् अयं न किमपि करोति किन्तु सर्वकर्ता, अयं लोकस्य स्रष्टा। यतः तस्मिन् गुणराशिः नास्ति चेत् तस्य प्रणिधानं कथं वा, मनसः प्रणिधानं तस्मिन् कथं वा कर्तुं शक्यते? निर्गुणे निराकारे वियति यथा मनसः प्रणिधानं कर्तुं न शक्यते, तद्वत् निर्गुणे निराकारे ब्रह्मणि अपि मनसः प्रणिधानं कथं कर्तुं शक्यते? तथा च तस्मिन् गुणविशेषाः पतञ्जलिना अभ्युपगम्यते। अत एव विशेष शब्दं प्रायुङ्क्ता पुरुष विशेष ईश्वरः। तत्र विशेषाभिधेयं किम्
इदमेव सूत्रेषु उच्यते। सः क्लेश कर्म विपाक आशयैः अपरामृष्टः। यस्य अस्य पुरुषस्य सांख्याभिप्रेतस्य प्रकृति संबंधात् क्लेशानां संबंधो भवति। दुःखोऽपि क्लेशः, दुःखमपि क्लेशः, क्वचित् सुखमपि क्लेशः भवति। यतः किञ्चित् यद् वैषयिकं सुखं भवति तस्य अनुभवानन्तरं दुःखमेव भवति। बहुभोजनेन सुखं भवति, परन्तु भुक्त्यनन्तरम् उदरभारः, अत एव तस्य व्यजनं स्वीकृत्य वातादिषु उपवेशः, किञ्चित् निद्राकरणम् इत्यादि सर्वं क्लेशनिमित्तमेव भवति। अतः यद्यद् वैषयिकं सुखं तद् दुःखसम्भिन्नम् इति कृत्वा तदपि क्लेशशब्दाभिधेयम् एव भवति। कर्म अत्र व्यासस्य भाष्ये, योऽयं व्यासभाष्यम् इति दृश्यते सूत्रस्य, तत्र भाष्ये क्लेशादीनां विशिष्य विवरणं दत्तं। कर्मणः सम्बन्धः वर्तते जीवस्य पुरुषस्य, तथा विपाक कर्मणः यद्यत् फलं वर्तते तस्यापि पुण्यपापादीनां सम्बन्धः तस्य वर्तते। निरन्तरं नानाविध आशयाः रागद्वेषादयः तत्र प्रवर्तन्ते, परन्तु एतैः सर्वैः अपि अपरामृष्टः अयं पुरुषविशेषः। पूर्वोक्तस्य पुरुषस्य सकाशात् अत्यन्तं विलक्षणभूतः एषः पुरुषविशेषः, सः ईश्वर इत्यभिधीयते। इति ईश्वरस्य स्वरूपं। सः विज्ञाता, तत्र नियति निरतिशयं सर्वज्ञबीजम् अथवा तस्य निरतिशयं सार्वज्ञबीजम् इदमपि सूत्रम्। तत्र पतञ्जलिराह सः सर्वज्ञः। तथा च ईश्वरस्य स्वरूपं सर्वज्ञ, सर्वं जानाति सः। सर्वज्ञता तृप्तिरगाधबोधः ईश्वरस्य स्वरूपमिदं। तस्मिन् सर्वज्ञत्वमस्ति, तृप्तिः संतृप्तिः सर्वदा यद्यत् प्राप्तव्यं तत्सर्वं प्राप्तमिति सः आप्तकामः। अतएव तृप्तिरस्ति, अगाधबोधः अनादिबोधः, सर्वज्ञता तस्मिन् अस्ति। स्वतन्त्रता वर्तते, नित्यम् अलुप्तशक्तिः, यदा कदापि तस्य शक्तेः लोपः न भवति। अनन्तशक्तिश्च विभोः विधिज्ञाः षडङ्गानि अभ्युपगच्छन्ति इति। एवं षड्विध ऐश्वर्यं भगवति अभ्युपगम्यते योगशास्त्रकारैः। तथा च षड्गुणैश्वर्य संपन्नत्वात् अयमेव ईश्वरः भगवान् इति शब्देन कथ्यते। भगशब्दः षड्गुणैश्वर्यवाचको भवति। ऐश्वर्यस्य समग्रस्य, वीर्यस्य यशसः श्रियः, ज्ञान वैराग्ययोश्चैव षण्णां भग इतीरणा इति भगशब्दः ऐश्वर्यं वक्ति। तादृश षड्गुणैश्वर्य संपन्नत्वादेव अयम् ईश्वरः भगवान् इत्यभिधीयते। भगवती चित्तवृत्ति निरोधः एव ईश्वर प्रणिधानम् इति शब्देन कथ्यते। स च ईश्वरः यतः सर्वज्ञः अत एव सः पूर्वेषामपि गुरुः कालेन अनवच्छेदात् इति इदमपि सूत्रम्। अनेन सूत्रेण सः सर्वेषामपि ईश्वरः गुरुः भवति इति तस्य सर्वज्ञत्वम् एव विशिष्य प्रतिपादयति। अस्तु, अस्य ईश्वरस्य बोधकः कः? केन शास्त्रेण ईश्वरः प्रतिपत्तव्यः? यदि वेदेन, यदि वा शास्त्रेण, तर्हि अध्यात्मशास्त्रमिदं जातं, कथं वा योगशास्त्रम् इत्यादि शङ्का जायते। तदर्थं सः वदति तस्य वाचकः प्रणवः इति सूत्रेण। प्रणवेन अयम् ईश्वरः वाच्यो भवति। प्रकर्षेण नौति इमम् ईश्वरम् इति प्रणवः ओङ्कारः, अकार उकार मकार नाद बिंदु घोष शांत अतिशांत रूप षडक्षरोपेतः। स च त्रिमात्रः सर्वदा अस्माभिः उपास्यः। त्रिमात्रः प्रणवो वाच्यः। अयम् अनन्तमात्रान्तोऽपि भवति। योऽयं त्रिमात्रः प्रणवः सः ओम् इति सावकाशम् उच्यमानः अनन्तमात्रः योगशास्त्रे उपयुज्यते, चित्तवृत्तिनिरोधे उपयुज्यते। तस्य वाचकः प्रणवः इति पतंजलि सूत्रम् अंगीकृत्यैव सर्वत्र योगशाखासु प्रणवः योगस्य बीजमिति स्वीक्रियते। सम्प्रति वयं पश्यामः यत्र कुत्रापि योगस्य अभ्यासः भवति चेत् तत्र ओङ्कारनादः भवति। प्रणवस्य प्रणवः भवति। प्रणवो नाम प्रकर्षेण नुतिः तत्र भवति। तारः इति तस्य नाम। योगेन मनसः तारणं येन भवति, तारयति मनः भगवतीति तारः इति तदुच्यते। संसारचक्रात् तारणादपि ओङ्कारः तारशब्दाभिधेयो भवति। तादृशः प्रणवः
तस्य भगवतः वाचकः। अतः योगे संपद्यमानः पुरुषः योगकाले मनसः अंतर्मुखतां संपाद्य तन्मनः भगवती सर्वज्ञे सर्वशक्तौ सर्वनियामके ईश्वराभिधेये एकाग्रं कृत्वा तत्र स्थिरकालं स्थित्वा ततः पुनः तन्मनः बहिरानीय लोके प्रवृत्तो भवति इत्येषः योगस्य क्रमः। तत्र तज्जपस्तदर्थभावनम् इत्यपि एकं सूत्रम् अत्राहं समापयामि। ईश्वरस्य वाचकः अयं मन्त्रः प्रणवमन्त्रः। तस्य प्रणवस्य जपः कर्तव्यः। प्रणव जपः योगे एकः अंगभूतं कर्म भवति। तज्जपो नाम कः? नात्र स्फटिकमणिं स्वीकृत्य प्रणवमन्त्रस्य संख्यां परिगणय्य तस्य जपः अत्र प्रणवजपः इति नोच्यते, किन्तु तज्जपः तदर्थभावनम्, ओंकारस्य अर्थस्य अनुसन्धानम्। इत्थञ्च योगकाले अयमेव सता एव सबीजः समाधिः इति तत्र उत्तरत्र वदति। अयमेव सूत्रकारः सबीजसमाधिः, सबीजो योगः एषः इत्युक्ते परमात्मनि ईश्वरपदाभिधेये ये गुणाः सन्ति ओंकारेण अभिधीयन्ते। आततत्वात् ओतत्वात् सर्वत्र ओतप्रोतत्वात् अयम् ओम, सर्वपूर्णत्वात् अयम् ओम इत्येवम् अकार उकार मकारात्मके ओंकारे सर्वे वेदार्थाः अंतर्गताः। तादृशाः योऽयं बीजमन्त्रस्य अर्थाः समग्र वेदार्थभूताः वर्तन्ते, तेषाम् अनुभावनं तेषाम् अनुचिन्तनम् अस्मिन् ईश्वरे कर्तव्यम् इत्येतदेव योगस्य सबीजत्वम्। अयं सबीजयोगः अत्र पतञ्जलिना योगशास्त्रे प्रतिपादितः। स च अन्ते मया उपसंहारकाले एतावदुच्यते। ईश्वरः योगशास्त्रस्य अविभाज्यम् अङ्गम्। विना ईश्वरं योऽयं योगः लोके प्रवर्तमानो दृश्यते सः न निष्प्रयोजनः, किन्तु केवलम् ऐहिक प्रयोजनः। ऐहिकं प्रयोजनं केवलं तस्य भवति। योऽयं मानव देहः अस्मासु वर्तते, इह चेदवेदीत् अथ सत्यमस्ति न चेदिहावेदीत् महती विनष्टिः इत्यादि उपनिषद्वचनानुसारेण अस्मिन् शरीरे पारत्रिकं श्रेयः साधनीयं भवति। तच्च साधनं योगमार्गेण यदा कर्तुम् अवकाशः वर्तते तदा तस्मिन् योगे तादृशस्य अवकाशस्य निराकरणम् अस्माभिः न कर्तव्यम्। योऽयं पतञ्जलिः ईश्वर प्रणिधानात् इत्याह तादृशम् ईश्वर प्रणिधानम्, ईश्वर भक्तिः, ईश्वरे मनसो निवेशः सर्वैरपि अवश्यं कर्तव्यः। ईश्वरे मनोनिवेश रूपस्य तथा प्रणवार्थ चिंतन रूपस्य बीजस्य च यदा प्रवेशः योगे भवति सः ऐहिकम् अपि सर्वं फलं प्रददाति, विशिष्य मनसः शान्तिं प्रददाति, अपि च बाह्यं भगवत्प्रीतिरूपं विशिष्यं पुण्यस्वरूपं फलमपि अस्मासु सम्पादयति इति अस्य प्रपञ्चस्य बन्धनिरसने निःश्रेयसप्राप्तये च अयं योगः सोपानभूतो भविष्यति इत्यतः ईश्वर सहित योगस्यैव सर्वत्र प्रसारः विशिष्य भवेत् इति मदीयाम् आशाम् अपि अत्र निवेद्य एतस्य अवकाशस्य दातुः अस्माकं गुरवे श्री नागसंहिते महोदयाय विशिष्य प्रणामं समर्पयामि। तथा ये श्रोतारः ये च एतद्विषये जिज्ञासवः अत्र पुरतः अन्यत्र दूरे श्रोतारः भवन्ति तान् सर्वान् अपि अभिनन्दामि। मदीयात् वाग्व्यापारात् विरमामि। नमस्काराः। एतावत् कालपर्यन्तं न्यूनातिन्यूनम् एकहोरापर्यन्तं योगनये ईश्वरस्वरूपम् इति विषयमधिकृत्य सूपन्यस्तं डॉक्टर एच सत्यनारायणराव महाभागैः तत्र योगे ईश्वरस्य अपेक्षा अस्ति वा न वा, केचन ईश्वरस्य अपेक्षा अस्ति इति वदन्ति, केचन नास्ति इति वदन्ति। अतएव ईश्वरस्य अपेक्षा अस्ति इति सूत्रे एव
ईश्वर प्रणिधानाद् योगः इत्युक्तम् इति एतद् वाक्यं विवृण्वन्तः